ओ, श्री परमात्मने नमः अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वत्थं प्राहुरव्यम् संश्रियस्य पर्णानि यस्तं वेद स वेदवेत् पदश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणः प्रवृद्धा सन्ततानि कर्मानुगन्धीनि मनुष्य लोके सेह ततोपलभ्यते नान्तो न ना चादेव न च सम्प्रतिष्ठा अश्वत्थमेन सङ्गशस्त्रेण धृेन छित्वार्जितव्यम् यस्मिन् लता न निवर्तन्ति भू तमेव तर्जम् पुरुषं प्रपद्ये यत प्रवृति प्रसृता पुराणि निर्मासङ्गा विनिवृत्त कामा द्वन्द्वसौम्ये गच्छन्ति तत् न सूर्यो न शाङ्को न पावकः यद्गत्वा निवर्तन्ते तद्धाम परमं मम ममैवं ीवभूतः सनातनः कर्षति शरीर वायुगन्धानि वाशयात् श्रोतम् चक्षु स्मर्शनञ्च रसनम् राणमेव च अदिष्टाय मनश्चायम् विषयानुपसेवते उत्क्रामं स्थितम् वापि भुञ्जान् वा